देव गुरु ब्रह्मकेश जय गुरु कुशलम परकेश जय देव ओ श्री जय देव कवेरूपितम गुरुते मुदम गुरुते मुदम मंगल मंजुल गीतम जय जय सर्वेभ्यो नमः। वंदे वाणी विनायकौ वाचालम् वक्तुं प्रभुयते गिरिम् कृपयातमहं वन्दे परमानन्दमाधवम्। नमः सर्वेभ्यः। उत्तर प्रदेश संस्कृत संस्थानेन संचालित ऑनलाइन प्रशिक्षण पाठ्य सत्य भाषा शिक्षण कक्षाणां माध्यमेन गीता गौरवम् आधृत्य बौद्धिक सत्रं समाचर्यते। यस्य अंतर्गतम् एतत् विद्वद् व्याख्यानं समायोजितं वर्तते। तत्र परम सौभाग्येन समागतः मुख्य अतिथिः श्रीमान् विवेकानंद महोदयः विद्यते। तस्य हार्दं स्वागतम् अभिनन्दनं च। कार्यक्रमस्य अस्य प्रेरणा स्रोतः मान्य निदेशक महोदयाय समग्र संभाषण योजनायाः पर्यवेक्षणं या करोति श्रीमती योजना सर्वेक्षिके डॉक्टर चंद्रकला साक्य महोदय यस्य नेतृत्वेन प्रशिक्षणमिदं प्रचलति तादृशः सुधीष्ट कुमार मिश्र महाभागः प्रशिक्षण समन्वयने कक्षा प्रबंधने प्रशिक्षक प्रबंधने च निरंतरं तत्पराः श्रीमन्तः धीरज मैठाड़ी
दिव्यरंजन, सुश्री राधा शर्मा इत्येते महाभागाः कार्यक्रम संचालक सत्यप्रकाश मिश्र इत्येते आचरणादि कार्यक्रमेषु भागग्रहणम्। अन्ये योजनायाः छात्रिणः आत्मीयाः भ्रातरः भगिन्यः भवतां समेषां अपि हार्दं स्वागतं च। सर्वविदितमेव अस्मद् ऋषि परंपरा यद् कस्यचित् कार्यक्रमस्य शुभारम्भे तावत् आदौ मङ्गलाचरणं किंवा ईश वन्दना भवति। तामेव परम्पराम् अनुसरन् अहं मङ्गलाचरणाय सत्यं पाठक महोदयम् आह्वयामि। महोदयः आगत्य मङ्गलाचरणं करिष्यति। सत्यं पाण्डे महोदयः। सर्वेभ्यः नमो नमः। ओम हरिः ओम गणानां त्वा गणपतिगुं भवामहे प्रियाणां त्वा प्रियपतिगुं भवामहे निधीनां त्वा निधिपतिगुं भवामहे वसो मम आहं जानि गर्भधम् त्वं जासि गर्भधम्। धन्यवादाः महोदयः। अधुना ज्ञानस्य अधिष्ठात्री देवी भगवती सरस्वत्याः वन्दनायै प्रीति महोदयाम् आह्वयामि। महोदया सरस्वती वन्दनां कुर्वन्तु। धन्यवादः महोदय। धन्यवादः महोदय। सरस्वती वन्दना। तुषारे हारे भव सर्वस्नावृता चुप शंकर प्रभृति सदा वंदिता। विचार सार परुमा जगदाकिनी हारिणी महयदा अंधकारा स्फटिक कुमालिकां विदधती मासने स्थिता गीतां परमेश शारदा शारदा शारदा। धन्यवादाः महोदय सरस्वती वन्दनाय मधुरकण्ठेन भगवती सरस्वत्याः वन्दनां कृतवान्। धन्यवादाः। संस्थान गीतिका निमित्तम् अहम् आकारयामि। भूमिका अग्रवाल महोदयां महोदय संस्थान गीतिकां प्रस्तौतु। भूमिका अग्रवाल महोदय।
भ्यो नमः। श्रुति सार भार विचार हारम् ग्रहयत् प्रतिपल्मलम् ऋच संस्कृतिं जनमोहिनीं संवर्धयत् कविकुल्कलम् ऋषि मुनि महापुरुषादिभूषित संस्कृतं जनयत् सुतम् संस्थानम् एतद् जयतु भुवि उत्तरप्रदेशजम् अद्भुतम् वसुधादि कविकम्य रचना सारकम् गुणी मन्दिरम् भवभूति पञ्चम वेद भारत भाव भावन चैन्दिरम् कवि कालिदास कला कलापम् दर्शयत् कवि संस्कृतम् संस्थानम् एतत् जयतु भुवि उत्तरप्रदेशजम् अद्भुतम् प्राकृत कवित्व विकासकम् मधुपालिकाव्य विभावकम् पुरुषार्थ संसर्जकम् प्रादेशिकम् गुरुदर्शकम् भाषा प्रसारम् धर्मलीनम् अलौकिकम् बुद्धभावितम् संस्थानम् एतद् जयतु भुवि उत्तरप्रदेशजम् अद्भुतम् योग प्रयोग पुरोहितादि सुराष्ट्र वैभव रक्षकम् नितराणि मीलित चक्षुषाम् द्रुतम् एव नेत्र विमोचितम् साहित्य दर्शन मूल कीर्ति नवीन कवि गुण शोधकम् संस्थानम् एतद् जयतु भुवि उत्तरप्रदेशजम् अद्भुतम् उत्तरप्रदेशजम् अद्भुतम्। धन्यवाद। जयतु संस्कृतम् जयतु भारतम्। धन्यवादाः। अतीव मधुरकण्ठया संस्थानगीतिका प्रस्तुतवत्यै हार्दं स्वागतं। अतिथि देवो भव इति शास्त्रवचनम् अनुपालयन् समागतस्य अतिथेः वाग्पुष्पैः आतिथ्यं कर्तुं स्वागतगीताय मुदिता श्रीवास्तव इति गीतम् आह्वयामि। महोदया आगत्य स्वागतगीतं प्रस्तौ। मुदिता श्रीवास्तव महोदया। जी माताजी नमो नमः। मामहिनीयमेधाविं त्वदीयं स्वागतं कुर्मः। विरोगीर्वाणिभाषायाः त्वदीयं स्वागतं कुर्मः। दिनं नो धन्यतमन्येतत् इयं मङ्गलमयी वेला वयं यद् बालकायते त्वदीयं स्वागतं कुर्मः। न काचिद् भावनावतिः न काचिद् साधना शक्ति परं च
धातुषुमाञ्जलिभिः त्वदीयं स्वागतं कुर्मः किमधिकम् ब्रूमहे श्रीमन् निवेदनम् एतद्वैकम् न बाला विस्मृतिर्नयनाः त्वदीयं स्वागतं कुर्मः महामहे नियमेधाविन् त्वदीयं स्वागतं कुर्मः त्वदीयं स्वागतं कुर्मः। नमो संस्कृताय। जयतु भारतं जयतु संस्कृतं। नमो नमः। मधुर कंठेन लक्ष्मीकांत धन्यवाद योऽन्तः मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरः स्वधाम्ना अन्याश्रवणात्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। सर्वेभ्यो नमः। उत्तर प्रदेश संस्कृत संस्थानेन ऑनलाइन प्रशिक्षण पाठ्यक्रम निर्माण योजनायाः अंगत्वेन संचालितानां प्रथम द्वितीय स्तर संस्कृत भाषा शिक्षण कक्षाणां माध्यमेन संस्कृत पक्षः समाचर्यते। तस्य अंतर्गत आयोजिते कार्यक्रमेऽस्मिन् भवतां सर्वेषामपि हार्दं स्वागतम् अभिनन्दनं च करोमि। अद्य अस्माकं सौभाग्यं यत् संस्कृतस्य परम विद्वांसः अस्मन् मध्ये समागताः सन्ति। तावदहं समागतानां भागवत शास्त्र मर्मज्ञानां सरस कथा वक्तॄणां कार्यक्रमस्य मुख्य वक्तॄणां डॉक्टर मिश्र महोदयानां हार्दं स्वागतम् अभिनन्दनं च करोमि। सत्रस्य प्रेरणादायकानां अस्मत् संरक्षकानां मान्य निदेशकानां विनय श्रीवास्तव महोदयानां हार्दं स्वागतम् अभिनन्दनं च करोमि। संस्थानेन संचालितायाः समग्र संभाषण योजनायाः या पर्यवेक्षकं करोति तादृश योजनायाः सर्वेक्षिकायाः डॉक्टर चंद्रकला शाक्य महोदयायाः हार्दं स्वागतम् अभिनन्दनं च करोमि। समग्रे प्रशिक्षणं येषां नेतृत्वे सम्पाद्यते तादृश प्रशिक्षण प्रमुखानां सुदृष्ट कुमार मिश्र महाभागानामपि हार्दं स्वागतम् अभिनन्दनं च करोमि। योजना समन्वये कक्षा प्रबंधने च निरन्तरं निरतानां शिक्षण समन्वयकाः श्रीमान धीरज मैठाणी महाभागाः, श्रीमान दिव्यरंजन महाभागाः, सुश्री राधा शर्मा इति एतेषां हार्दं स्वागतम् अभिनन्दनं च करोमि। सह संचालने सहकृतवतोः श्रीमान जेपी तिवारी महोदयानां, सत्यप्रकाश विश्व महोदयानां कार्यक्रमे मंगलाचरणं, गीतिकां, प्रतिभा प्रदर्शनम् इति एतेषु भागग्रहणं ये करिष्यन्ति तेषां शिक्षार्थिनाम् अन्येषाम् उपस्थितानां योजनायाः अस्याः प्राणभूतानां शिक्षार्थिनाम् अन्य सामाजिक जनानां च हार्दं स्वागतम् अभिनन्दनं च करोमि। धन्यवादः। धन्यवादाः। स्वागताय च शब्देन अर्थातः अनुभवकथनाय महोदयम्
आह्वयामि अनुभवं कथयन्तु। ओम परमात्मे नमः। मम नाम मृगेंद्र नाथ मिश्रा। अहम एका वैमानिकी कंपनी मध्ये वरिष्ठ प्रबंधक पदात् सेवानिवृत्ता अस्मि। अहम अभियांत्रिकी विषये स्नातक अस्मि। मम संस्कृत शिक्षा प्राथमिकी स्तरे एव अभवत्। अतः मम रुचि संस्कृत भाषायाम् अस्ति। सेवाकाले समयाभावात् मम संस्कृत भाषा शिक्षणस्य अवसरः नासीत्। अतः मम संस्कृत संभाषणस्य रुचि अपूर्णा आसीत्। अधुना मम संज्ञाने आगतम् यत् उत्तर प्रदेश संस्कृत संस्थान द्वारा ऑनलाइन संस्कृत शिक्षण योजना प्रचलति। अतः अहम स्वनामाङ्कनम् ऑनलाइन संस्कृत शिक्षणं कक्षायां करितवान्। अहम इदानीं द्वितीय स्तरीय संस्कृत शिक्षण कक्षायां पठामि। फलतः किञ्चित् संस्कृतेन वक्तुं शक्नोमि। मम गुरुवः सन्ति डॉक्टर सत्यप्रकाश मिश्रा। नित्यं नूतन ज्ञानस्य प्राप्तिः भवति। जयतु संस्कृतं, जयतु भारतम्। धन्यवाद। धन्यवादाः कथनाय। धन्यवादाः। अधुना गौरवं श्रीमद् भागवत गीता पाठाय आशीष त्रिपाठी महोदयम् आकारयामि। कृपया श्रीमद् भगवत गीतायाः पाठम् आशीष त्रिपाठी। आशीष त्रिपाठी महोदयः सरामः लघुकथा वाचनाय महोदयाम् आकारयामि। महोदय महोदय। नमो नमः गुरुजी। सर्वेभ्यः नमो नमः। एकस्य काकस्य मुखे रोटिका आसीत्। सः वृक्षस्य उपरि शाखायाम् अतिष्ठत्। तत्र एकः लोमशः तत्र आगच्छत्। लोमशः काकस्य मुखे रोटिका दृष्ट्वा अचिन्तयत् यदि एषः मुखं वृत्तन्त करोति तदा अस्य रोटिका नीचौ प्रतिष्ठति। अहं च खादिष्यामि। सः उच्चो मुखं कृत्वा वदति, हे काक, त्वं तु अति सुन्दरः असि। तव स्वरः अपि मधुरः भवेत्। काकः
धन्यवादाः महोदयाय धन्यवादाः श्रीमद् भागवत गीता पाठाय उत्तमचंद्र देवांगन महोदयम् आह्वयामि। महोदयः श्रीमद् भगवद्गीतायाः पाठं प्रस्तौति। उत्तमचंद्र देवांगन महोदयः। सर्वेषां नमो नमः। मम नाम उत्तम चंद्र। अहम छत्तीसगढ़स्य राज्यस्य दुर्गमण्डलस्य भिलाई नगरे निवसामि। अहम श्रीमद्भगवद्गीतायाः तृतीयाध्यायात् श्लोकान् पठामि। श्लोक संख्या 21। यद्यदाचरति श्रेष्ठः तत्तदेवेतरो जनः स यत्प्रमाणम् कुरुते लोकस्तदनुवर्तते। महापुरुष यत् आचरणं करोति तत् अन्ये पुरुषा अन्ये जनाः अपि तथैव आचरन्ति। सः यत् किमपि सिद्ध्यति तत् सर्वमानव समुदाय तदनुसारं व्यवहारं कर्तुम् आरभते। सः यत् अधिकार स्थापयति तत् जगत् अनुवर्तते। श्लोक संख्या 22। न मे पार्थास्ति कर्तव्यम् त्रिषु लोकेन किंचन नानवाप्तं वाप्तव्यम् वर्त एव च कर्मणि। हे अर्जुन, न मे त्रिषु लोकेषु कर्तव्य न च मम किमपि प्रतियोग्यं तथापि कार्ये निरतः तिष्ठामि। श्लोक संख्या 23। यदि है हम न वर्तेयम् जातु कर्मण्यतन्द्रितः मम वर्तमानुवर्तन्ते मनुष्याः पार्थ सर्वशः। यथा हे पार्थ, यदि कदाचित् अहं सावधानः भूत्वा कर्मणि प्रवृत्तः अस्मि तर्हि मम महती भवितुम् अर्हति। यतो हि जनाः मम मार्ग सर्वथा अनुसरन्ति। श्लोक संख्या 24। यदि उत्सीदेयुरिमे लोका न कुर्याम् कर्म चेदहम् शङ्करस्य च कर्ता श्यामुपहन्याम् इमाः प्रजाः। हे पार्थ, यदि कदापि अहं सावधानः भूत्वा स्वकर्तव्यं न करोमि तर्हि मम महती हानिः भवितुम् अर्हति। यतः मनुष्याः मम मार्गं सर्वथा अनुसरन्ति। यदि अहं कार्यं न करोमि तर्हि एते सर्वे जनाः नष्टाः भविष्यन्ति। इति उक्त्वा स्वकीयवाणीं विरमयामि। जयतु भारतम्, जयतु संस्कृतम्। धन्यवादाः महोदयः। अधुना श्रीमद् भगवद्गीतायाः पाठाय ललिता मिश्रां महोदयाम् आकारयामि। महोदया श्रीमद् भगवद्गीतायाः पाठं प्रस्तौति। ललिता मिश्रा महोदया। हरि ओम नमो नमः महोदय नवे नमः सर्वेभ्यः। ओम श्री परमात्मने नमः। अथ तृतीयोऽध्यायः
अर्जुन उवाच ज्यायसि चेत् कर्मणस्ते यथा बुद्धि जनार्दन तत्किं कर्मणि घोरे मां योजयसि केशव व्यामिश्रेण इव वाक्येन दिग्मोहयसीव मे तदेकं वद निश्चिन्त्य येन श्रेयोऽहमाप्नुयाम् लोकेऽस्मिन् द्विविधा श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा या प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणामनारम्भात् कर्म्यं पुरुषोऽस्मते न च पुण्यसनादेव सिद्धिं समधिगच्छति न हि कश्चित् क्षणमपि जातु तिष्ठत कर्मकृत् कार्यते ह्यवसः कर्म सर्वप्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा त्याचारः स उच्यते यस्त्वित्य इन्द्रियाणि मनसा आरभते अर्जुन कर्मेन्द्रिये हि कर्मयोगं सत्तो स विशिष्यते नियतं कुरु कर्म त्वं कर्मणः शरीरयात्रापि स्वतेन प्रसिद्ध्येतव कर्मणः यज्ञार्थात् कर्मणो यनन्यन्त्र कोऽयं कर्मबन्धन तदर्थं कर्म कौन्तेय संगः समाचर सह यज्ञः प्रजा सृष्ट्वा उवाच प्रजापतिः अनेन प्रसविष्यते यमीश दृष्टिष्टकामधुक् देवान् भावयतानेन देवा भावयन्तु वा परस्परं भावयन्तः श्रेयःप्यजत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादो कर्मयोगो नाम तृतीयोऽध्यायः। हरि ओम् तत्सत्। नमो नमः। धन्यवादः। श्रीमद्भगवद्गीतायाः पाठम् अतीव मधुरकण्ठया प्रस्तुतवती भगिन्यै धन्यवादाः व्याहरामि। अधुना श्रीमद्भगवद्गीतायाः पाठः प्रस्तुष्यन्ति विष्णुशर्मा महोदयः। शर्मा महोदयम् आह्वयामि। महोदयः श्रीमद्भगवद्गीतायाः पाठं कुर्वन्ति। विष्णुशर्मा महोदय। मया शक्तिमनः पार्थ योगं निदन्मदाशयः असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु ज्ञानं तेऽहं सविज्ञानमिदं वक्ष्याम्यः शेषतः यज्ञात्वा नेह वशिष्यते मनुष्याणां सहस्रेषु कश्चित् यतते सिद्धये एतमपि सिद्धानां कश्चिन् नास्ति तत्त्वतः भूमिरापो अनलो वायुः मनो भूतानि सर्वाण्युपधार्य अहं तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय भूतं संसूत्रे सोऽप्सु कौन्तेय प्रकाशि शशिसूर्यौ सूर्यदेषु पौरुषं नशो ततः पृथिव्यां च तेजश्चास्मि विभावशो शिवमांशवप्नुतेषु तपश्चास्मि तपस्विषु सर्वभूतानां सनातनं बुद्धिर्बुद्धितामस्मि तेजस्विनामहं बलं बलवतां चाहं रागां रागे विवर्जितं धर्मभूतेषु कामोऽस्ति भगशवः सात्विका भाव राजसास्तामसाश्रये
न विवेति तान् विद्धि न तेषु मयि भावेरेभि सर्वमिदं जगतः नाभिजानाति मामेव देवी हे च गुणमयि तया मामेव तरन्ति ते न मां दुष्कृतिनो साधुमा आसुरं भावमाश्रिता विद्या भजन्ति मां जनाः सुकृति जिज्ञासुर्थार्थी ज्ञानी च तद्विषः नित्ययुक्ता एकभक्तिर्विशिष्यते ज्ञानिनो भक्त्यर्थ महं प्रियः उदारा सर्व एवेते ज्ञानी तात्मेव मे मतम् सात्मा मामेवामुत्तमां गतिं जन्नामन्ते मां प्रपद्यते वासुदेवः सर्वमिति स महात्मा सुदुर्लभः यस्ते ज्ञानः प्रपद्यन्ते अन्यदेवताः तं नियममास्थाय प्रकृत्या नियतः स्वया तनुं भक्तः मिच्छति चला प्रधां तामेव विद्यामहम् श्रद्धायुक्तस्य मे विलीयते च ततः कामान् मन्ये फलं तेषां तद्भवेदशाम् इमामपि व्यक्तिमापन्नं मन्ये परं भावं जानन्तो मम सर्वस्य माया समागतः मूढो अयं नाभिजानाति संकेतानि वर्तमानानि चार्जुन भविष्यानि भूतानि मां कश्चन इच्छति शब्देन भारत सर्वभूतानि सन्मोहः परन्तप यत्ततं पापं जन कर्मणां मुक्ता भजन्ते माम् मोक्षाय मम दीर्घसनं मुक्तात्मं तमिति साधिभूतादिदेवं मां यज्ञं च ये विदुः ज्ञानकालेऽपि च मां ते विदुः ॐ भगवद्गीता शुक्लसंहिता संवादे ज्ञान विज्ञान योगो धन्यवादाः महोदयः। अतीव मधुर कण्ठेन श्रीमद्भगवद्गीतायाः पाठः प्रस्तुतवन्तः। धन्यवादाः। यस्य कालस्य वयं प्रतीक्षां कुर्वन्तः स्मः सः कालः अधुना समागतः। अस्मिन् कार्यक्रमे महता सौभाग्येन समायातः संस्कृतविद्वांसः राजकीय विद्यालये शिक्षकपदं सम्पादनं कुर्वन् श्रीमान् विवेकानन्दवर्यः अत्र विराजमानाः। तं संस्कृतिं प्रति महोदयम् अहं प्रार्थयामि यत् अस्माकं मार्गं प्रशस्तीकर्तुम् उद्बोधनं कुर्वन्तु। श्रीमान् विवेकानन्द महोदयाय। सर्वेभ्यो नमो नमः। ध्वनिः आगच्छति वा? आं महोदय, सम्यक्तया आगच्छति। अस्तु, धन्यवादाः। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे कृष्णं वन्दे जगद्गुरुं। जय सद्गुरुदेवं परमानन्दम् अमर शरीरम् अविकारी निर्गुण निर्मूलम् धरिस्थूलम् काटन शूलम् भवभारी सूरत निज सोहम् कलिमल खोहम्
जन मन मोहत छवि भारी, अमरापुरवासी सब सुख राशि, सदा रस विकारी। सर्वेभ्यो नमो नमः। अद्य पुनः मम कृते सौभाग्यस्य विषयो अयं वर्तते। अत्र विराजमानाः सर्वे विद्वांसाः ये सन्ति, ये छात्र बान्धवाः सन्ति, ये शिक्षकवर्याः सन्ति, ये अध्यापकाः सन्ति, ये प्राध्यापकाः सन्ति, ये अस्यां योजनायां प्रमुखाः सन्ति। तेषां कृते सर्वेषां कृते भूरिभूतो यतोहि एतेन माध्यमेन अस्मिन् केवलं जनपदे नैव, अस्मिन् केवलं प्रान्ते नैव, अस्मिन् केवल देशे नैव, परन्तु सर्वस्मिन् विश्वे सर्वत्र संस्कृतस्य प्रचारः प्रसारः प्रचलति इति सौभाग्यस्य विषयः वर्तते। यतोहि विषयः निर्धारितः अस्ति गीता गौरवः। विशेषतया तो सर्वे जानन्ति एव कि गीता भगवत् श्री कृष्ण मुखारविन्देन उद्धृता अस्ति। अर्जुनः श्रोता, प्रमुख श्रोता रूपेण तत्र विराजमानः अस्ति। गीता रूपेण या मुख्य वक्ता आसीत् सा तत्र आसीत् भगवान् श्री कृष्णः। प्रमुख रूपेण श्रोता आसीत् अर्जुनः। गुरु रूपेण शिष्य रूपेण अपि तत्र भावः दृश्यते। तर्हि ये यत्र कुत्रापि मम कृते शिक्षाप्रद विषयो अस्य वाचनं कुर्वन्ति, मम कृते किञ्चित् ज्ञानं दास्यन्ति, ते अपि गुरुवत् मम कृते आवश्यकः अस्ति। वस्तुतः कृष्णं वन्दे जगद्गुरुं। जगद्गुरुवः तु कृष्णः अस्ति एव, परन्तु यः कोऽपि एक सुन्दर विचारमपि यदि मम कृते प्रस्तौति तर्हि अवश्यमेव मम कृते गुरुवः भवति। तत्र सन्देहः न कुर्यात् कि अनुजः अस्ति, अग्रजः अस्ति, तत्र आयु श्रेष्ठः न भवति, तत्र ज्ञान श्रेष्ठः भवति। तर्हि ज्ञानेन एव मम कृते अत्र विचारः क्रियते, आवश्यकः भवति। गीता जीवने परमम् आवश्यकम् अस्ति। आवश्यकं तु सर्वत्र किञ्चिदपि यदि ज्ञानं मम कृते मिलति, यत् प्राप्यते, तत्र आवश्यकं तु भवति एव, परन्तु गीतायां किमस्ति, गीतायां मम कृते, मम जीवनस्य कृते, मम विश्वस्य कृते, मम परिवारस्य कृते, मम विचारस्य कृते, मंगलजीवनस्य कृते किं किम् आवश्यकम् अस्ति, गौरवास्पदं विषयः गौरवास्पदं बिन्दवः के के सन्ति, तत्र किञ्चित् ध्यानम् अवधेयम् आवश्यकम्। यतोहि गीतायां तु भगवान् श्रीकृष्णः वदन्ति एव कर्मण्येवाधिकारस्ते मा फलेषु कदाचन। परन्तु सर्वत्र यदि तत्र अस्ति प्रयोजनं विना बन्धोऽपि न प्रवर्तते, प्रयोजनं विना कोऽपि कार्यं न करोति, परन्तु भगवद्गीतायां किं कुर्वन्ति, कर्मण्येवाधिकारस्ते। तुलसीदास अपि कथयन्ति कर्म प्रधान ईश्वरराखा। कर्मस्य तु आवश्यकता भवति एव, कर्मणा जायते किन्तु कर्मण्येव विनीयते। कर्मस्य प्रधानता सर्वत्र सर्वस्मिन् शास्त्रेषु तत्र कर्म प्रधानता परिदृश्यते। तर्हि आवश्यकम् इति अस्ति कि जीवने कर्म प्रधानम्। तत्र एक बिन्दु इतोपि शिक्षाप्रदमं कृते अस्ति कि जीवने शुभचिन्तकानां कौरवानां महती सेना आसीत्, परन्तु कोऽपि अवशिष्टानां
यतो हि यदि दुर्विचारम मम मनसि आगच्छति, यदि केषाञ्चन जनानाम् अधिकारः, केषाञ्चन जनानां भूमिः, तस्य यदि तत्र धनं, तस्य धनं यदि अन्यायेन, यतो हि अन्यायोपार्जितं वित्तं 10 वर्षाणि तिष्ठति, प्राप्ते चैकादशे वर्षे तद्मूलं तत् भविष्यति। तर्हि अन्यायरूपेण यदि वयम् अर्जयामः, अन्यायरूपेण यदि वयं किञ्चित् सामग्रीम् अर्जयामः, तर्हि तस्य उपयोगं यदि वयं कुर्मः, तर्हि जीवने हानि अवश्यमेव भवति। तर्हि तत्र विचारम् अवश्यमेव करणीयम्। परन्तु अधिकारः इतोपि अस्ति। एक कविना मया श्रुतं यत् जहाँ सच न चले तहाँ झूठ सही, जहाँ न मिले वहाँ झूठ सही। तर्हि तत्र तु आवश्यकता भवति एव यत् सत्यस्य तत्र प्रमुखरूपेण सत्यस्य रूपेण कार्यं न भवति, किञ्चित् प्रयोगं कर्तुं शक्नुमः, परन्तु सर्वत्र सत्यस्य प्रयोगम् अवश्यं करणीयमपि। तत्र गीतायां प्रथमे अध्याये अपि भक्तिरूपेण तत्र भक्ति ज्ञान कर्म, भक्ति ज्ञान भक्ति योगः, कर्मयोगः, ज्ञानयोगः, तत्र तु सर्वत्र विषयः अस्ति एव। तो जीवने शोक मोह ये विषयाः ये सन्ति, भय, तेन किं भवति, मम जीवने उन्नति बाधिता भवति। किं करणीयम्? हानिलाभ जीवन मरस यस अपयस विधिः। तत्र कृष्णः अपि योगः समत्वम् उच्यते, समत्वं योग उच्यते। यदि जीवने कष्टमपि भवति, तर्हि यत् जीवने किञ्चिदपि शोकः तु भवति, मनसि जानन्ति एव, सर्वेषां मनसि भवति, शोकः भवति, परन्तु शोकान्ध न भवेत्। शोकरूपी जीवने, शोकरूपी अंधकार मम जीवने न भवेत्। यतोहि शोके एव व्याप्तः यदि वयं भवामः, तर्हि अग्रे कार्यं कथं करिष्यामः? तर्हि शोक मोह अधिकं न मोह सकल व्याधिन कर्मूलम्। तर्हि मोहस्य अधिकता अपि जीवने निरर्थका भवति, कार्ये निष्फला भवति। तर्हि मोह अधिका न भवेत्। मोह भवति मम सन्तानोपरि भवति, धनोपरि भवति, अन्येषां सामग्री अपि भवति, तत्र मोहः भवति, तर्हि तत्र न भवेत्। भयः अपि मम जीवने अधिकता न भवति। भयं यदि भवति, तर्हि कार्ये आत्मविश्वासः अपि परमावश्यकः। नानाप्रकारेषु क्लेशेषु तत्र भयः एव प्रमुख पदमस्ति, प्रमुख कारणं भवति। जीवने कष्टः न भवति, कष्टः न आगच्छति, कोऽपि कारणम् अपि नास्ति कष्टस्य, परन्तु केवलं भयः तत्र कारणम् अस्ति। तेन जीवने अग्रे यदि वयं चलामः, तर्हि भयकारणेन वयं कार्यं कर्तुं न शक्नुमः। तर्हि भय अपि दूरं कर्तुं परमावश्यकम् अस्ति। तत्र जीवने यदि गीता रूपेण भगवद् श्रीकृष्णस्य विचारं कुर्मः, श्रीकृष्णः सर्वत्र केवलं भक्तिमय वातावरणं, प्रेम रूपेण वातावरणं वितरति, परन्तु गीतायां तत्र अर्जुनं प्रति यदि कथयति युद्धं तस्य कारणं भवति, यदि मम अधिकारः वस्तु परिभवति, तत्र आवश्यकमपि भवति मम कृते, मम परिवारस्य कृते अपि दायित्वं यत् निर्धारितम् अस्ति, तत्र दायित्वस्य निर्वहनमपि परमावश्यकं भवति। सर्वत्र अहिंसा माध्येन कार्यं न भवितुं शक्नोति। तर्हि तत्र जीवने परमावश्यकं भवति किञ्चित् संघर्षं, किञ्चित् लेशमात्रं हिंसा अपि परमावश्यकं भवति। तेन किं भवति? तेन जीवने उन्नतिः आगच्छति। मम परिवारस्य भरणं पोषणं कथं भविष्यति? गीतायां सद्गुरुः
आश्रयम परमावश्यकम भवति। सद्गुरु आश्रयेण दुष्करः कार्यः, दुष्करं कार्यं यदि भवति सा अपि सुकरं भवितुं शक्यते। गुरुर् आज्ञा गरीषि, गुरुमाध्यमेन केचन कार्याणि भवन्ति, कानिचन कार्याणि भवन्ति, तत्र कार्यं या भवति सा सुकरम् अपि भवति। तत्र विचाराणां, गुरूणां विचाराणां मम जीवने सुपरिणामः भवति। शिरोधार्यम् अवश्यमेव करणीयम्, यतोहि गुरोर् आज्ञा गरीयसि, पितुर् आज्ञा गरीयसि, मातुर् आज्ञा गरीयसि, तर्हि आवश्यकं तु भवति एव सर्वत्र, परन्तु विचारम् अपि अवश्यमेव करणीयम्। यत्र कुत्रापि वयं समाजे द्रष्टुमः कि मातुर् आज्ञा गरीयसि, पितुर् आज्ञा गरीयसि, तर्हि तत्र शास्त्रेषु लिखितम् अस्ति, सः मम जीवने, यः कोऽपि मम जीवने परस्परं निरन्तरं मम कृते उत्तमं विचारं हृदये पालयति, तस्य कृते उत्तमः विचारः मम मनसि। क्रोधं न भवेत्, यदि आज्ञा ददाति पितुः, पिता आज्ञा ददाति, माता आज्ञां ददाति, गुरु आज्ञा ददाति, यः कुत्रापि केषाञ्चन समय किं भवति कि समाजे यदि माता कथयति बालकः भो पुत्र किञ्चित् वस्तुम् आनयतु, परन्तु मम मनसि भवति कि नहि तत्र तु मया गमनीयं, मम तु कार्यम् अन्यत्र अस्ति, तर्हि कथम् अहं वस्तुम् आनयामि। तर्हि तत्र यदि समयः अस्ति तर्हि अवश्यमेव कार्यं करणीयम्। क्रोधः न भवेत्, क्रोधात् भवति सम्मोहः, सम्मोहात् स्मृतिविभ्रमः, स्मृतिभ्रंशात् बुद्धिनाशो, बुद्धिनाशात् प्रणश्यति। तर्हि विषयाणां चिन्तनम् आवश्यकम् अस्ति। क्रोधेन जीवने कार्यं न कर्तुं शक्नोति। प्रेम्णा जायते, प्रेम्णा सर्वत्र यत्र कुत्रापि यदि वयं भ्रमामः तर्हि प्रेम्णा स्नेहेन बहु कार्याणि भवितुं शक्नुवन्ति। बाह्य कार्याणि, आंतरिक कार्याणि अपि, आंतरिक मम हृदये, मम जीवने, मम शरीरे ये सन्ति, मम भयः, मम प्रेमः, यत् संवेगाः ये सन्ति, तत्र सर्वत्र यदि प्रमुखः संवेगः अस्ति तत् प्रेम आवश्यकं, स्नेहेन अपि आवश्यकं कार्यं कर्तुं शक्नुमः सर्वत्र। क्रोधात् भवति सम्मोहः, अविवेकः, कार्य अकार्य विषयः। अकारणं क्रोधम् अपि निरर्थकं भवति। अकारणं सकारणं यत्र कुत्रापि भवति तो क्रुद्धो हि सम्मोहः, मूढः भवितुं शक्नुमः। जीवने क्रोधस्य सर्वथा त्याज्यं करणीयं, परन्तु यत्र कुत्रापि जीवने अकारणं कोऽपि मम उपरि प्रहारं करोति, मम उपरि भाषया दुर्व्यवहारं करोति, तत्र किञ्चित् क्रोधम्, अल्पं क्रोधम् आवश्यकं भवति। यदि क्रोधः तत्र न भविष्यति तर्हि तु सर्वे मम उपहासं करिष्यन्ति। तर्हि आवश्यकं तत्रापि अस्ति। जीवने यदि गीतायां प्रवेशं कुर्मः तर्हि तत्र साधु संगति अपि आवश्यकम्। एक कली आधी तुलसी संगत साधु की हरे कोटि अपराध। सत्संगति कतः किं न करोति पुंसां, सत्संगति जीवने अपि आवश्यकम्। यथा संगति भवति तथा गति भवति, तथा मति अपि भवति। तर्हि सत्संगति भवति तर्हि सुगति भवति। और दुस्संग जनानां यदि संगति भवति तर्हि दुर्गति। तर्हि यदि दुर्गति भवन्तः
इच्छन्ति तर्हि दुराणां जनानां दुष्टजनानां दुर्जनानां संगमं परन्तु यदि सुगतिम् इच्छन्ति जीवने सुविचारम् इच्छन्ति जीवने सुव्यवहारम् इच्छन्ति सुमनसि इच्छति तर्हि ये सुविज्ञाः सन्ति ये सुविचारकाः सन्ति ये सुजनाः सन्ति ये सज्जनाः सन्ति तेषां संगमं तेन जीवने अवश्यमेव निरन्तरम् अविचलम् प्रसन्नताम् आयाति जीवने उन्नतिम् आयाति तर्हि मुखारविन्देन सर्वत्र यत्र कुत्रापि वयं गच्छामः निरर्थकं प्रयोजनं विना दुर्भाषा प्रयोगं न कुर्मः इति अपि सङ्कल्पम् संस्कृतभाषीयाः ये जनाः सन्ति ये ते कुत्रापि गत्वा कदापि निरर्थकं न वदन्ति इति देवभाषायाः प्रमुखता अस्ति न वा तर्हि देवभाषा यदि वयं पठामः तर्हि अवश्यमेव एकं ध्यातव्यं यत् सर्वत्र सुमधुरता भवेत् अधरं मधुरं वदनं मधुरं सर्वत्र मधुरता व्यतरेत् कुत्रापि गत्वा तर्हि विषयः दीर्घकरः अस्ति तर्हि आवश्यकम् इति अस्ति कि जीवने सर्वत्र गीतायाः प्रचारः ये संस्कृतज्ञाः सन्ति तेषां परमं दायित्वम् अस्ति भगवद्गीतायां यद् लिखितम् अस्ति यत् समाजस्य कृते लिखितम् अस्ति यत् मम परिवारस्य कृते लिखितम् अस्ति मम सुकुटुम्बस्य कृते लिखितम् अस्ति मम जीवनस्य कृते लिखितम् अस्ति मम मित्राणां कृते लिखितम् अस्ति मम बान्धवानां कृते लिखितम् अस्ति तेषां कृते अवश्यमेव प्रसारयामः तेन किं भविष्यति तेन एकदिनम् अवश्यमेव ते अधुना अस्मिन् समये तु न जानन्ति कि संस्कृतं किम् आवश्यकम् अस्ति न वा परन्तु जीवने एकम् अपि वाक्यं मम जीवनं परिवर्तनं कर्तुं शक्नोति तर्हि तस्मिन् समये एकः समयः अवश्यमेव जीवने आगच्छति तत्र जीवने संस्कृतस्य महतायाः विषये सः ज्ञानं प्राप्नोति तर्हि मम दायित्वम् अस्ति मम शिक्षकाणां दायित्वम् अस्ति मम छात्राणाम् अपि दायित्वम् अस्ति ये सुविज्ञाः सन्ति तेषां सर्वेषां दायित्वम् अस्ति समाजे यत् नैतिक मूल्यरूपी बिन्दवः गीतायां सन्ति भ्रातृप्रेम अस्ति जीवने भय क्रोध लोभ मोह इत्यस्य त्याज्यम् इत्यादीनां त्याज्यमपि करणीयम् अस्ति इति वयं कुर्मः तर्हि जीवने साफल्यं न प्राप्नुमः तर्हि मम वारं मङ्गलकामना अस्ति महत् सौभाग्यस्य विषयः इदम् अपि अस्ति ये छात्राः सन्ति ये छात्ररूपेण सन्ति वस्तुतः अहं जानामि ते छात्राः न सन्ति परन्तु छात्रवत् रूपेण शिक्षां ग्रहणं कुर्वन्ति इति अपि सौभाग्यस्य विषयः देवभाषा सर्वत्र प्रसारं कुर्वन्ति ये शिक्षकाः सन्ति तेषां कृते अपि मङ्गलकामना निरन्तरम् अहर्निशं सर्वत्र परिश्रमं कुर्वन्ति यत्र तत्र गत्वा परिश्रमं कुर्वन्ति छात्रेण सह परस्परं वार्तां कुर्वन्ति यत्र कुत्रापि शङ्का भवति तत्र समाधानं कुर्वन्ति ये योजना प्रमुखाः सन्ति संस्थान पक्षतः सुधिष्ठिमहोदयः धीरज महोदयः ये यः कोऽपि अपि अस्मिन् अस्यां सेवायां संलग्नः सन्ति ते प्रशंसकाः सन्ति ते अवश्यमेव धन्यवादः तेषां धन्यवादं परमावश्यकम् अस्ति यतोहि अहं पश्यामि निरन्तरं सर्वत्र गत्वा परिश्रमं कुर्वन्ति तर्हि ये अस्यां योजनायां सन्ति तेषां कृते पुनः एकवारं नमस्कारं करोमि
ये छात्राः सन्ति छात्ररूपेण सन्ति वस्तुतः छात्राः न सन्ति तथापि तेषां सर्वेषां कृते अपि मङ्गलकामनां करोमि जीवने सर्वत्र एवं प्रकारेण परस्परं प्रेम भावना भवेत् जीवने अधिकं क्रोधम् अधिकं लोभः अधिकं मोहः अधिकः दया न भवेत् तर्हि आवश्यकमस्ति सर्वत्र जीवने उत्तमं कार्यं कुरु सत्सङ्गतिः कुरु दुर्जनानां सङ्गतिं न कुरु इति उक्त्वा अहं विरमामि सर्वेषां कृते पुनः एकवारं धन्यवादं करोमि जयतु संस्कृतं जयतु भारतम्। धन्यवादाः अतिथिरूपेण समागताः महोदयः संक्षिप्तैः शब्दैः अतीव सारल्येन श्रीमद्भगवद्गीतायाः सारः प्रकटितवन्तः। महोदयेभ्यः भूरि भूरि स्वागतं व्याहरामि। समागतेभ्यः अतिथिचरणेभ्यः धन्यवाद ज्ञापनं कर्तुं प्रशिक्षक वर्यं श्रीमन्तं डॉक्टर सत्यप्रकाश मिश्र महोदयम् आकारयामि। महोदयः वाक्पुष्पैः धन्यवादं ज्ञापयन्तु। डॉक्टर सत्यप्रकाश मिश्र महोदयः। नमो नमः।
धन्यवाद।
धन्यवादाः महोदयः महोदयाय अपि धन्यवादं व्याहरामि। अधुना अस्माकं कार्यक्रमः समाप्तिं प्रति गच्छति। शान्तिमन्त्र अर्थं ललिता मिश्रा महोदया आह्वयामि। महोदया शान्तिमन्त्रं प्रस्तौतु। ललिता मिश्रा महोदया। नमो नमः सर्वेभ्यः। नगरे नगरे ग्रामे ग्रामे विलसत संस्कृत वाणी। नगरे नगरे ग्रामे ग्रामे विलसत संस्कृत वाणी। सदने सदने जन जन बदने जयतु चिरं कल्याणी। सदने सदने जन जन बदने जयतु चिरं कल्याणी। सत्यशील सौंदर्य समीरा रत्नकला अतिसारा। सत्यशील सौंदर्य समीरा ज्ञान जला गति सारा। छल छल कल कल प्रभवतु दिशि दिशि। छल छल कल कल प्रभवतु दिशि दिशि। पावन संस्कृत धारा। नगरे नगरे ग्रामे ग्रामे विलसत संस्कृत वाणी। नगरे नगरे ग्रामे ग्रामे विलसत संस्कृत वाणी। सदने सदने जन जन बदने जयतु चिरं कल्याणी। जयतु चिरं कल्याणी। ॐ सर्वे भवन्तु सुखिनः। सर्वे सन्तु निरामयाः। सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरि ओम श्री गुरुभ्यो नमः। हरि ओम नमः सर्वेभ्यः। धन्यवादाः महोदयायै। वयं ध्यानं दद्मः। एतत् लिङ्गमात्र बौद्धिकसत्रनिमित्तमासीत्। श्वः वयं पूर्ववत् लिङ्गद्वारा कक्षाम् आगच्छामः। अथवा वयं गन्तुं शक्नुमः। धन्यवादाः सर्वेभ्यः। नमो नमः। नमो नमः सर्वेभ्यः। नमो नमः महोदय। नमो नमः। नमो नमः आचार्य महोदय। नमो नमः। नमो नमः नमो नमः गुरुदेव। नमो नमः गुरुदेव।